इयं आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधि तिवारी। आदौ मुख्य वार्ताः। पञ्चदशतः अष्टादश पर्यन्त वर्गेभ्यः बालेभ्यः अद्य आरभ्य टीकाकरण अभियानं प्रचलिष्यति। प्रधानमन्त्री नरेन्द्रमोदी मेरठनगरे मेजर ध्यानचन्द्र खेल विश्वविद्यालयस्य आधारशिलां स्थापितवान्। पश्चिम बंगाल प्रशासनेन ओमिक्रॉन संक्रमणस्य कारणेन अद्यारभ्य कठोर प्रतिबन्धनाय आदेशः पुनः प्रदत्तः। अपि च क्रीडा वार्ता। भारत दक्षिण अफ्रीका देशयोः मध्ये द्वितीया क्रिकेट टेस्ट प्रतिस्पर्धा श्वः आरभ्य जोहानिसबर्ग स्थले भविष्यति। प्रियाः श्रोतारः, देशे कोविड महामारी संकटं इदानीमपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैव आचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु, मुखनासिकावरकं धारयन्तु, सामाजिकदूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधमपि सावधानतापि। इदानीं वार्ताः विस्तरेण। पञ्चदशतः अष्टादश पर्यन्त वर्गेभ्यः बालेभ्यः अद्य आरभ्य कोवैक्सीन इत्यस्य कोरोना प्रतिरोधी सूच्यौषधस्य मात्रायाः आरम्भः भविष्यति। एतदर्थं कोविन पोर्टल इत्यस्मिन् बालाः स्वपञ्जीकरणं विधातुं शक्नुवन्ति। पञ्जीकरणार्थं विद्यालयस्य परिचयपत्रम् उत वा आधारपत्रम् अनिवार्यम् अस्ति। अस्मिन् आयुवर्गे षड्कोटितोप्यधिकाः बालाः सम्मिलिताः भविष्यन्ति। स्वास्थ्य परिवार कल्याण मंत्री डॉ मनसुख मांडविया पञ्चदशतः अष्टादश पर्यन्त वर्गाणां बालानां सूच्यौषध पञ्जीकरणाय समाह्वानं कृतवान्। असौ स्वीय ट्वीट संदेशे कथितवान् यत् यदि बालाः सुरक्षिताः सन्ति तर्हि देशस्य भविष्योऽपि सुरक्षितः। तेन संसूचितं यत् नववर्षस्य शुभावसरे अद्यारभ्य बालानां सूच्यौषधाभियानं कोविन पोर्टल इत्यस्मिन् समारब्धम्। प्रधानमन्त्री नरेन्द्रमोदी मेरठनगरे मेजर ध्यानचन्द्र खेल विश्वविद्यालयस्य आधारशिलां स्थापितवान्। अस्य विश्वविद्यालयस्य स्थापना सरधाना स्थलस्य सलावा कैली ग्रामयोः विधीयते। प्रायः सप्तशतं कोटि मूल्यव्ययेन एतस्य निर्माणकार्यं भविष्यति। देशस्य सर्वेषु भागेषु विश्वस्तरीयस्य क्रीडा केन्द्रस्य स्थापनार्थं अथ खेल संस्कृतिं संवर्धयितुं प्रधानमन्त्री विशेष रूपेण ध्यानं अवधारयति। अस्याः एव परिकल्पनायाः साक्षात्करणाय मेजर ध्यानचन्द्र खेल विश्वविद्यालयस्य स्थापना क्रियते। अस्मिन् विश्वविद्यालये क्रीडांगणं समेत्य सर्वाणि अत्याधुनिक खेल सम्बद्धानि सौविध्यानि भविष्यन्ति। पश्चिम बंगाल प्रशासनेन ओमिक्रॉन संक्रमणस्य कारणेन अद्यारभ्य कठोर प्रतिबन्धनाय आदेशः पुनः प्रदत्तः। मुख्यसचिवः एचके द्विवेदी राज्ये वर्तमान कोविड स्थितेः समीक्षानन्तरं प्रतिबन्धस्य घोषणां कृतवान्। घोषणानुसारं अद्यारभ्य सर्वाणि शैक्षणिक संस्थानानि पिद्धानि भविष्यन्ति। प्राशासनिक गतिविधिषु अपि एकस्मिन् समये 50% एव कर्मचारिणः कार्यरताः भविष्यन्ति। प्रधानमन्त्री नरेन्द्रमोदी मंगलवासरे 11 वादने त्रिपुरा मणिपुर क्षेत्रौ प्रतिगमिष्यति। तत्र सः इम्फाले 800 कोट्यधिक 4,000 अधिकानां रूप्यकाणां 22 परियोजनानां उद्घाटनं शिलान्यासं च विधास्यति। एतासु परियोजनासु मार्गसंरचना, पेयजल आपूर्तिः, स्वास्थ्य नागरिक विकासः, कला संस्कृतिः इत्यादयः सम्मिलिताः सन्ति। परियोजना उद्घाटनानन्तरं अगरतलायां मध्याहे 2 वादने प्रधानमन्त्री महावीर वीर विक्रम विमानपत्तन स्थाने नवीन एकीकृत टर्मिनल भवनस्य उद्घाटनम् अपि करिष्यति। इति वार्ताः।